महिम्न पारन्ते परम विदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच सर्वस्वमति परिमाणावधि गृणन् ममापेश स्तोत्रे हर निरपवाद परिकरः अतित पन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्ववार्चिने पतति न मनः कस्य न वचः मधुस्फिता वाच परमृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदं मम त्वेतां वाणीं गुणकथनपुण्येन् भवतः पुनामित्यर्थेऽस्मिन् पुरमथन् बुद्धिर्व्यवसिता तवैश्वर्यं यत्तज्जगदुदयरक्षाप्रलयकृत् त्रयि वस्तु व्यस्तं त्रिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणिं विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादानिति च अतर्क्यैश्वर्यै त्वय्यनवसरदुस्थो हतधियः कुकर्तोऽयं काश्चिन्मुखरयति मोहाय जगतः अजन्मानो लोका किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद्भुवनजननेकः परिकरो यतो मन्दा स्वां प्रत्यमरवरसंशेरत इमे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदपथ्यमिति च रुचिनां वैचित्र्यादृजुकुटिलनापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्षखट्वाङ्गं परशुरजिनं भस्मफणिन कपालं चेतीयः तव वरदतन्त्रोपकरणम् सुरास्तां तां वृद्धिं दधति तु भवद्भूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवैर्जिह्रे मित्वां न खलु ननु धृष्टा मुखरता तवैश्वर्यं यत्नाद्यदुपरि विरर्चिन् हरिरधः परिच्छेतुं यातावनिलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्यत्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहून भृतरणकण्डूपरवशान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फूर्जितमिदम् अमुष्यत्वसेवासमधिगतसारं भुजवनम्
बलात् कैलासे पीत्वदधिवसतं विक्रमयतः अलभ्या पाताले प्यलसचलितांगुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सुत्राम्णो वरद परमोच्चैरपि सतिम् अधश्चक्रे बाण परिजन विधेय त्रिभुवनः न तच्चिन्त्रं तस्मिन् वरिवसितरी त्वच्चरणयो न कस्याप्युन्नत्यै भवति शिरसत्वै यवनतिः अकाण्ड ब्रह्माण्ड क्षयचकित देवासुर कृपा विधेयस्यासिद्यस्त्रिन्नयन विषं संहृतवतः सकल्माशः कण्ठे तवन कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गव्यसनिनः असिद्धार्थानैव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखाः सपश्यन्निश्यत्वामितरसुरसाधारणमभूत् स्मरस्मर्तव्यात्मा न हि वशिशुपथ्यपरिभवः महीपादाघाताद्व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्यत् भुजपरिघरुग्णग्रहगणम् मुहुद्यौर्दौस्थं यात्यनिभृतजटा ताडिततटा जगद्रक्षायै त्वं नटसि ननु वामै विभुता वियद्व्यापी तारा गणगुणितफेनोद्गमरुचिः प्रवाहो वाराम यः पृषत लघुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमिति अनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथश्रोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिः शर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयैः क्रीडान्त्यो न खलु परतन्त्रः प्रभुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोः यदेकोने तस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषः त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां क्रतौ सुप्ते जाग्रत्त्वमसि फलयोगे क्रतुमतां वकर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवम् श्रुतौ श्रद्धान् बद्ध्वा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृता ऋषीणामार्त्विज्यं शरणदसदस्यः सुरगणाः क्रतुभ्रंशस्त्वत्तः क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुं श्रद्धा विधुरमभिचाराय हि मखाः प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहिद्भूतामृरमयिषु मृष्यस्य वपुषा धनुष्पाणेर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं ते द्यापी त्यजति न मृगव्याधरभसः स्वलावण्याशंसा धृतधनुषमहनाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि
यदि स्त्रैणं देवी यमनिरतदेहार्धघटनात् अवैति त्वामद्धा बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहर पिशाचा सहचराः चिताभस्मालेप स्रगपि नृकरोटी परिकरः अमंगल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तृणां वरद परमं मंगलमसि मनः प्रत्यक्चित्ते सविधमविधायातमरुतः प्रहृष्यद्रोमाण प्रमदसलिलोत्सङ्गतिदृशः यदा लोक्याह्लादं हृद इव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत्किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योमत्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रति गिरं न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं तिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्यैर्वर्णैर्स्त्रिभिरभिदधत्तीर्णविकृति तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तव्यस्तं त्वां शरणदगृणात्योमिति पदम् भवः शर्वो रुद्रः पशुपतिरथोग्रः सह महान् तथा भीमेशानाविति यदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणिहित नमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमः नमः शोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति चेत क्लेशवश्यं क्वचेदं क्वच तव गुणसीमो लङ्घिनी शश्वदृद्धिः इति चकितममन्दीकृत्य मां भक्तिराधाद् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनी पत्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालम् तदपि तव गुणानामीश पारं नयाति असुरसुरमुनीन्द्रैरर्चितसेन्द्युमौले ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठ पुष्पदन्ताभिधान रुचिरमलघुवृत्तै स्तोत्रमेतच्चकार अरहर नवद्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्य स भवति शिवलोके रुद्रतुल्यस्तथात्र
प्रचुरतरधनायो पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरास्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरुः परम् दीक्षादानं तपस्तीर्थं ज्ञानं यागादिका क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीं कुसुमदशननामा सर्वगन्धर्वराज शशिधरवरमौलेर्देवदेवस्य दास स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षित् दिव्यदिव्यं महिम्ना सुरगुरुमभिपूज्य स्वर्गमोक्षैकहेतुं पठति यदि मनुष्य प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैः स्तूयमाना स्तवनमिदममोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारी सर्वमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रियतां मे सदाशिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्त मुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिष हरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः इति श्रीपुष्पदन्तविरचितं श्रीशिवमहिम्नस्तोत्रं सम्पूर्णम् ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय।